Jai Shri Krishna. I am making this video as part of Gita Olympiad 2025. Today I am going to recite first 5 shlokas from Adhyay 10th, which is Vibhuti Yoga. श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमौ वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदुःसुरगणाः प्रभवन्न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादि च वेत्ति लोकमहेश्वरम् असम्मूढः समर्थ्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यन्दमश्रमः सुखं दुःखं भवो भावो भयै चाभयमेव च अहिंसा समता तुष्टिस्तपोदानै यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः. जय श्री कृष्ण.